अभिरामी नामधेयस्य अभिरामी पुरटादि नक्षत्रे दीपमहेश्वरी आइल नक्षत्रे अंगमणि विशाख नक्षत्रे आरवनुष नक्षत्रे पद्मजा पुराण नक्षत्रे सकुटुम्बानां सपरिवाराणां सत्यनारायण समर्थ पूजां करिष्ये। श्रीवास गोत्रोद्भवस्य पुरुषोत्तम महर्षि नक्षत्रे उभा नक्षत्रे शिवकृष्णानामधेयस्य निष्ठा नक्षत्रे शिल्पा सकुटुम्बानां सपरिवाराणां सत्यनारायण स्वामी व्रत पूजां करिष्ये। श्रीवास गोत्रोद्भवस्य जट्टी नामधेयस्य सकुटुम्बानां सपरिवाराणां समस्तमङ्गलाप्यर्थं श्रीवास गोत्रोद्भवस्य कक्राण गोत्रोद्भवस्य नक्षत्र उत्तर फाल्गुनी नक्षत्रे राशि कन्या राशौ जातस्य नामधेयस्य राखी नाम्न्याः मृगशे नक्षत्रे ऋषभ राशौ जातस्य सकुटुम्बानां कक्राण गोत्रोद्भवस्य अमित नामधेयस्य कक्राण गोत्रोद्भवस्य मीन राशि रेवती नक्षत्रे सकुटुम्बानां सपरिवाराणां सत्यनारायण समर्थ पूजां करिष्ये। श्रीवास गोत्रोद्भवस्य शुक्र गोत्रोद्भवस्य कल्याण चक्रवर्ती नामधेयस्य वृषरा नक्षत्रे चिरंजीवी राधिका रम्याः आरुद्रा नक्षत्रे धान्या नामधेयस्य पूर्वाषाढा नक्षत्रे सकुटुम्बानां सपरिवाराणां सत्यनारायण समर्थ पूजां करिष्ये। गोत्रोद्भवस्य இல்லைன்னா अमरजीत मूला नक्षत्रे यामिनी पुनर्वसु नक्षत्रे अभिजित कृतिका नक्षत्रे पूजा कृतिका नक्षत्रे आनिका स्वाति नक्षत्रे नियम नामधेयस्य निखिल पुष्य नक्षत्रे रश्ना पूर्वभद्रा नक्षत्रे शिवानी स्वाति नक्षत्रे सकुटुम्बानां सत्यनारायण समर्थ पूजां करिष्ये। यजमान गोत्रोद्भवस्य गोत्रोद्भवस्य कश्यप गोत्रोद्भवस्य नाम शरद नामधेयस्य दीपा नाम्याः ऋषभ नामधेयस्य अंकृत नामधेयस्य सकुटुम्बानां सपरिवाराणां समस्त सन्मंगलावाप्यर्थं सत्यनारायण स्वामी व्रत पूजां करिष्ये। गुड लक। अब बैठे। यजमान गोत्रोद्भवस्य अत्रे गोत्रोद्भवस्य लक्ष्मी नरसिंहशर्माणां पूर्वाषाढा नक्षत्रे अन्नपूर्णा उत्तराषाढा नक्षत्रे सिद्धार्थ नारायण नक्षत्रे साई गोपालकृष्ण नक्षत्रे सकुटुम्बानां सत्यनारायण समर्थ पूजां करिष्ये। यस या एक मिनट अब बैठ आइए। गोत्रोद्भवस्य भारद्वाज कृतिका नक्षत्र अरविंद नामधेयस्य भारद्वाज गोत्रोद्भवस्य मित्रा नक्षत्रे भारद्वाज गोत्रोद्भवस्य रोहिणी नक्षत्रे अर्जुन नामधेयस्य भारद्वाज गोत्रोद्भवस्य स्वाति नक्षत्रे रोहन नामधेयस्य सकुटुम्बानां सपरिवाराणां समस्त मंगलावाप्यर्थं सत्यनारायण समर्थ पूजां करिष्ये। नाम बोलिए। कश्यप गोत्रोद्भवस्य लव आनंद नामधेयस्य विभो सिंह नामधेयस्य शिखा चौहान नामधेयस्य सकुटुम्बानां सपरिवाराणां समस्त सन्मंगलावाप्यर्थं सत्यनारायण समर्थ पूजां करिष्ये। बैठे भारद्वाज गोत्रोद्भवस्य विशाखा नक्षत्रे श्रीराम शर्माणां उत्तर नक्षत्रे राजलक्ष्मी नाम्याः उत्तरायण नक्षत्रे वासुदेव शर्माणां पूर्व नक्षत्रे श्रीप्रिया मीनाक्षी नाम्याः
मूला नक्षत्रे वैद्यनाथ शर्माणां पुरटादि नक्षत्रे संहिता नाम्याः सकुटुम्बानां सपरिवाराणां समसंगाप्तं सत्यनारायण సజమాన్ రండి రండి సజమాన్ ఓకే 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 నేను ఫోన్ లోపల పెట్టాను బిజీ చాలా బిజీ ఉంది సజమానస గోత్రోద్భవస్య పైడపాల గోత్రోద్భవస్య శ్రీనివాస నామధేయస్య రాధా మాధుర్య నామ్య యశస్విని శ్రీకృష్ణ లక్ష్మి యశస్విని శ్రీకృష్ణ లక్ష్మీ నామ్యాः యజ్ఞికా నామ్యాः వెంకటేశ్వరరావు నామధేయస్య లక్ష్మీ నామ్యాः లక్ష్మణరావు నామధేయస్య కృష్ణవేణి నామ్యాः సకుటుంబానాం క్షేమస్థైర్య వీర్యవిజయారోగ్య ఐశ్వర్యాభివృద్ధ్యర్థం సత్యనారాయణ స్వామి వ్రత పూజాం కరిష్యే. మళ్ళీ అయిన తర్వాత సంకల్పం చేసి తీసుకుంటాం. అక్కడ పక్కన పెట్టండి, మంటపం దగ్గర పెట్టండి, మంటపం దగ్గర పెట్టేస్తాను. యజమానస్ గోత్రోద్భవస్య గోత్రం शांडिल्य गोत्रोद्भवस्य नाम बोलिए. राहुल नामधेयस्य पुष्पा नाम्या आरती नाम्याः ऋषभ नामधेयस्य रोनिक नामधेयस्य रामश्री नामधेयस्य सकुटुम्बानां सपरिवाराणां टच करो सकुटुम्बानां सपरिवाराणां समस्तमङ्गलाप्यर्थं चलो हाँ yeah Prashad, yeah, you can put in there. మేడం ఇది సత్యనారాయణ స్వామి అది సైడ్లో ఉంచండి, వాళ్ళు తీసుకుంటారు. ఇది లోకల్ పెట్టు. ఇమో సంకల్పం ఓ యజమానస గోత్రోద్భవస్య కౌండిన్యస గోత్రోద్భవస్య శ్రీరామలింగేశ్వరరావు నామధేయస్య ప్రకాశవంతనామధేయస్య స్వర్ణలతానామ్యా అనంత సూర్య కౌస్తుభ్ నామధేయస్య సకుటుంబానాం క్షేమస్థైర్య వీర్యవిజయారోగ్యైశ్వర్యాభ్యర్థం సత్యనారాయణ సమృత పూజాం కరిష్యే. ఓకే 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 వదిలే వదిలే వదిలే. గోత్రోద్భవస్య రవి నామధేయస్య అచ్యుత ఋషి గోత్రోద్భవస్య రమా నామ్యాः पूर्वाषाढ़ा नक्षत्रे सुमन नामधेयस्य आश्लेषा नक्षत्रे दीप्ति लक्ष्मी नाम्याः उत्तरा भाद्रपद नक्षत्रे नीलं नामधेयस्य अनुराधा नक्षत्रे सकुटुम्बानां सुनील नामधेयस्य सुमंत नामधेयस्य जया नाम्याः अनूप नामधेयस्य सहकुटुम्बानां सपरिवाराणां समस्त समंगलावाप्यर्थं श्रीमानस्य परब्रह्मगोत्रोद्भवस्य वेंकटलिंगण्णानामधेयस्य इंद्रम्मान मूलानक्षत्रे धनुराजो इंद्रम्मान कृतिकानक्षत्रे शुभराजो इंद्रम्मानाम्याः अविनाश नामधेयस्य शतभिषानक्षत्रे कुंभरा అది సైడ్లో పెట్టండి, అక్కడ వెనకాల పెట్టండి. रोमा नामधेयस्य उत्तराषाढ़ा नक्षत्रे मकरराशो अशोक नामधेयस्य कृतिका नक्षत्रे शुभराशो जातस्य जीना नामधेयस्य पुष्यमी नक्षत्रे कर्काटकराशो जातस्य निशा नाम्याः पुष्यमी नक्षत्रे कर्काटकराशो जातस्य संजय नामधेयस्य वृषिरा नक्षत्रे मिथुनराशो जातस्य मावीन नामधेयस्य रोहिणी नक्षत्रे वृषभराशो जातस्य आदित्य नामधेयस्य कृतिका नक्षत्रे वृषभराशो जातस्य अक्षय नामधेयस्य सकुटुम्बानां क्षेमस्थैर्य वीर्यविजय आयुः आरोग्य ऐश्वर्यसिद्ध्यर्थं सत्यनारायण स्वामी व्रत पूजां करिष्ये. Any more sponsor? అయింది.
Karampur Gotrodosya. Gotro name. గోత్రం కరింపూర్ గోత్రం. Karuri Gotrodosya. Raja Ram Namdesya. Swati Nakshatre. Aditi Namya. Karuri Gotrodosya. Pur Nakshatre. Hema Namya. రేవతి Revati Nakshatre. కర్మూర్ గోత్రం. Karmur Gotrodosya. Sakutumbalam Saparivaranam. Satyanarayana Savrta Pujam Krishya Simansa Gotrodosya. Ainul Gotrodosya. Prakash Namadesya. Shailaja Namya. Sarayo Namadesya. Sahasra Namadesya. Sakutumbalam Kshemasthirya Veer Vijaya Arogya Aishwarya Siddhyartham Satyanarayana Savrta Pujam Krishya Kuchundam. Any more sponsor? Gotrodosya Tadpal Gotrodosya Venkateshwara Rameshwari Satya Kalyan Chakravarti Ramdev Sarvambaram Samasta Mangalavápyaर्थम Satyanarayana Swamy Pujam Karishe Om Gotrodosya Om Namasadane Namasada Satpataye Namasakinam Purokanam Chakshushe Namo Dive Namo Praduvye Sapradadavam Me Gopaya Ye Jasabhya Sabhasata Karindriyavadakuru Sarvamayorupasata Sarvebhyo Sri Vaishnavebhyo Bhakta Mahajinebhyo Namah Asheshe Parishade Bhagavat Padamure Maya Samarpitam मां सौवर्णे मल्पेयसीमपि यत्किञ्चिद्दक्षिणामितोक्तदक्षिणामिताम्बूलं च स्वीकृत्य अस्मिन् दिने सेवा कर्तॄणां गोत्रोद्भवस्य वादुरगोत्रोद्भवस्य मकारनक्षत्रे संकल्पयितुम् अनन्तश्रीनिवासनामधेयस्य कुशिमी नक्षत्रे तल्लं नामधेयस्य आरुद्रा नक्षत्रे मैत्रेयी नाम्याः गोत्रोद्भवस्य अश्विनी नक्षत्रे राधिका नाम्याः पूर्ण नक्षत्रे विकास नामधेयस्य अविट नक्षत्रे प्रणव नामधेयस्य विराज गोत्रोद्भवस्य मूला नक्षत्रे उदय भास्कर नामधेयस्य प्रतिविशा नक्षत्रे प्रीति नाम्याः कृतिका नक्षत्रे अखिलेश नामधेयस्य सिंगल गोत्रोद्भवस्य कृष्ण मधु अरुगर्भाल नामधेयस्य नील नामधेयस्य रीतांबा नामधेयस्य अमया नाम्याः मोहा नामधेयस्य अनु नामधेयस्य शुभगोत्रोद्भवस्य गुरुस्वामी नामधेयस्य देवकी नाम्याः यतिराज नामधेयस्य केशव नामधेयस्य कमला नाम्याः वसंता नाम्याः आनंद नामधेयस्य योगिनाथ नामधेयस्य माणिकं नामधेयस्य प्रेमलता नाम्याः पालेटि गोत्रोद्भवस्य विशाखा नक्षत्रे अनुराधा नाम्याः रेवती नक्षत्रे विजयमोहन नामधेयस्य पूर्ण नक्षत्रे रंगनायकी नाम्याः भरणी नक्षत्रे अरविंद नामधेयस्य औडेश गोत्रोद्भवस्य मका नक्षत्रे रात्रि नामधेयस्य विशा नक्षत्रे सुशीला नाम्याः काश्यपस गोत्रोद्भवस्य आरुद्रा नक्षत्रे सत्यवेंकटा नामधेयस्य ज्येष्ठा नक्षत्रे शारदा नाम्याः उत्तराषाढा नक्षत्रे अपर्णा नाम्याः शुभगोत्रोद्भवस्य नारायण स्वामी नामधेयस्य पुनर्पूस नक्षत्रे मकार नक्षत्रे नीला नाम्याः भरणी नक्षत्रे शान नामधेयस्य अश्विनी नक्षत्रे सत्यभामा नामधेयस्य ताडगोत्रोद्भवस्य आयिल नक्षत्रे नंदकुमार नामधेयस्य मकार नक्षत्रे नंदस्वामी नामधेयस्य
पुराण नक्षत्रे चल्लम्बा नाम्याः कविट नक्षत्रे उमादेवी नाम्याः कौशिक गोत्रोद्भवस्य उत्तरा नक्षत्रे चंद्रशेखर नामधेयस्य अनुराधा नक्षत्रे उषाराणी नाम्याः नौ नामधेयस्य अविट नक्षत्रे नीरज नामधेयस्य भारद्वाज गोत्रोद्भवस्य नक्षत्रे आलोक नामधेयस्य कृतिका नक्षत्रे रामकुमार नामधेयस्य विपरिषट् गोत्रोद्भवस्य धनिष्ठा नक्षत्रे शिवनारायण नामधेयस्य पुरुषिरा नक्षत्रे नागसुनीता नाम्याः अश्विनी नक्षत्रे रविचंदना नाम्याः आश्लेषा नक्षत्रे ऋषिकेश नामधेयस्य शुभगोत्रोद्भवस्य उत्तराटाय नक्षत्रे उत्तप्पन नामधेयस्य रोहिणी नक्षत्रे कांता नाम्याः शुभनक्षत्रे मिथुली नाम्याः चित्ता नक्षत्रे गणेश मणियप्प नामधेयस्य केट नक्षत्रे वल्लियम्मै नाम्याः हस्ता नक्षत्रे तुलसी नामधेयस्य तदय नक्षत्रे मीनाक्षी नाम्याः श्रीवत्सगोत्रोद्भवस्य स्वागत्सं नामधेयस्य नेता नक्षत्रे रोहिणी नक्षत्रे सुधा नाम्याः आत्रेजा नक्षत्रे आनंद नामधेयस्य अश्विनी नक्षत्रे कृष्णा नामधेयस्य उत्तरा नक्षत्रे दिया नाम्याः या नक्षत्रे विक्रम नामधेयस्य भारद्वाज गोत्रोद्भवस्य श्रीनिवास नामधेयस्य अनुराधा नक्षत्रे वसुंधरा नाम्याः या नक्षत्रे नीता नाम्याः नीना नाम्या उमीसा नाम्या सी आई कंपनी नामधेयस्य अर्धस गोत्रोद्भवस्य मका नक्षत्रे रामसुब्बाराव नामधेयस्य विशाखा नक्षत्रे मालिनी नाम्याः पूर्वाभाद्रा नक्षत्रे अर्हान् नामधेयस्य उत्तराषाढा नक्षत्रे महती नाम्याः ईनाथ नामधेयस्य अदिति नाम्याः लता नाम्याः सत्या नाम्याः सुवर्णसगोत्रोद्भवस्य नक्षत्रे विवेक नामधेयस्य स्वाति नक्षत्रे पावनी नाम्याः अनुराधा नक्षत्रे अव्यन् नामधेयस्य मृषिरा नक्षत्रे ज्योति नामधेयस्य दयानंद नामधेयस्य नागरत्नम्बा नाम्याः भारतसगोत्रोद्भवस्य भरणी नक्षत्रे नंदु वेंकट नामधेयस्य वेंकटरत्नं नामधेयस्य धनिष्ठा नक्षत्रे अनुराधा नक्षत्रे उषा नाम्याः मुद्रोळगोत्रोद्भवस्य पति नक्षत्रे श्रीधर नामधेयस्य धनिष्ठा नक्षत्रे वेंकट अनिला नाम्याः उल्लट्लगोत्रोद्भवस्य आंजनेयो नामधेयस्य हनुमायम्म नाम्याः वेंकटसुब्बाराव नामधेयस्य कृष्णा नामधेयस्य त्रिपुणेरिगोत्रोद्भवस्य कृतिका नक्षत्रे उषा नाम्याः कृतिका नक्षत्रे अमरनाथ नामधेयस्य कृतिका नक्षत्रे प्रीति नाम्याः शुभगोत्रोद्भवस्य शीला नाम्याः प्रद्युम्ना नामधेयस्य राहुल नामधेयस्य निखिल नामधेयस्य शुभगोत्रोद्भवस्य ऋषिरा नक्षत्रे दक्षिणामूर्ति नामधेयस्य नीता नाम्याः निशाना नाम्या ओमीसा नामधेयस्य सी आई कंपनी नामधेयस्य तारकायन गोत्रोद्भवस्य ता नक्षत्रे त्रिमूर्ति नामधेयस्य अग्नि नक्षत्रे तेजा नाम्या उत्तराटाय नक्षत्रे सत्यनारायण नामधेयस्य पुनर्वसु नक्षत्रे हिया नाम्याः श्रवण नक्षत्रे रम्या नाम्याः काश्यपगोत्रोद्भवस्य योगेश नामधेयस्य श्रुति नाम्याः वेदत्रयी नामधेयस्य राज्वी नामधेयस्य श्रीकृष्णा नामधेयस्य
सरोजनामधेयस्य परब्रह्मगोत्रोद्भवस्य कृतिका नक्षत्रे इंद्रमानाम्याः मूला नक्षत्रे वेंकटलिंगनामधेयस्य ऋषि అయిపోయింది మరి సకుటుంబానాం काश्यपगोत्रोद्भवस्य हितेश नामधेयस्य शाबी नामधेयस्य सुजातानाम्या सोमनाथ नामधेयस्य विश्वनाथ नामधेयस्य गणवेश नामधेयस्य काश्यपगोत्रोद्भवस्य कुशवी नक्षत्रे वेंकटरामकृष्ण नामधेयस्य मूला नक्षत्रे विन्यानाम्याः पूर्वभाद्रा नक्षत्रे वेंकटकेशव नामधेयस्य शिशिरा नक्षत्रे शिल्पानाम्याः मौनवर्गोत्रोद्भवस्य शेषगिरिराव नामधेयस्य आश्लेषा नक्षत्रे पत्रिगोत्रोद्भवस्य मूला नक्षत्रे स्वरूप नामधेयस्य शुभनक्षत्रे संहितानाम्याः शुभनक्षत्रे अश्विन नामधेयस्य शुभनक्षत्रे नयनानाम्याः कौंडिन्यगोत्रोद्भवस्य कृतिका नक्षत्रे अरविंद नामधेयस्य निष्ठा नक्षत्रे चित्रानाम्यां रोहिणी नक्षत्रे अर्जुन नामधेयस्य आदि नक्षत्रे रोहन नामधेयस्य काश्यपगोत्रोद्भवस्य चित्रा नक्षत्रे कार्तिक नामधेयस्य मूला नक्षत्रे राघवन नामधेयस्य पुरुष नक्षत्रे भार्गवी नाम्या उत्तरा नक्षत्रे सौम्यलक्ष्मी नाम्या मूला नक्षत्रे प्रकाश नामधेयस्य आयुध नक्षत्रे आराधना नाम्या उच्चार गोत्रोद्भवस्य नरहरि नामधेयस्य अनुराधा नक्षत्रे भारती नाम्या विशाखा नक्षत्रे सुधीर नामधेयस्य आयल नामधेयस्य हेमंत नामधेयस्य मालिनी नाम्या श्री नामधेयस्य गोत्रोद्भवस्य सुसारेड्डी नामधेयस्य इंद्रादेवी नाम्या मैत्री नाम्या वेणुगोपाल रेड्डी नामधेयस्य लक्ष्मीदेवी नाम्या सिंधूरा नाम्या वैष्णवी नाम्या भार्गवी नाम्या कामलगोत्रोद्भवस्य वेंकटरेड्डी नामधेयस्य रेड्डी नामधेयस्य अनुराधा नक्षत्रे विशेष रेड्डी नामधेयस्य नक्षत्रे स्वप्नकला नाम्या विकास नामधेयस्य विकास रेड्डी नामधेयस्य विकास रेड्डी नामधेयस्य तरुणी नाम्या आर्या नामधेयस्य अनुराधा नक्षत्रे उदेश रेड्डी नामधेयस्य गोत्रोद्भवस्य पूर्वाभाद्रा नक्षत्रे वंशी नामधेयस्य कनिष्ठा नक्षत्रे शिरीषा नाम्या विशाखा नक्षत्रे युहानिताय नामधेयस्य विशाखा नक्षत्रे ऋतिक साय नामधेयस्य गोत्रोद्भवस्य आदि नक्षत्रे रवि नामधेयस्य रवि नक्षत्रे हिमा रवि नाम्या कुंडली गोत्रोद्भवस्य अरविंद रवि नामधेयस्य वैष्णवी नाम्या स्वाति नक्षत्रे आदर्श नामधेयस्य भारद्वाज गोत्रोद्भवस्य रेवती नक्षत्रे वंशी कृष्णा नामधेयस्य उत्तरफल्गुणी नक्षत्रे माधुरी नाम्या रोहिणी नक्षत्रे विद्या दिव्या नामधेयस्य शिवस्य गोत्रोद्भवस्य विशाखा नक्षत्रे वेंकटसाई कृष्णा नामधेयस्य नक्षत्रे नागपूर्णमानता नाम्याः श्रीगोत्रोद्भवस्य प्रषला नक्षत्रे बाबू नारायण नामधेयस्य षला नक्षत्रे हिंदू पूर्णिमा नाम्या श्रवण नक्षत्रे नामधेयस्य हस्ता नक्षत्रे अर्जुन नामधेयस्य रेणुका गोत्रोद्भवस्य हिंसा नक्षत्रे वेणुकानंद प्रसाद नामधेयस्य स्वाति नक्षत्रे अनुजालाम्याः सतिभिषा नक्षत्रे नैजालाम्याः कृतिका नक्षत्रे एकांत नामधेयस्य शिवा नक्षत्रे विकास नामधेयस्य शुभगोत्रोद्भवस्य सा नक्षत्रे मुलन नामधेयस्य नक्षत्रे दूरागा नामधेयस्य मका नक्षत्रे अविषा नाम्या कौशिकगोत्रोद्भवस्य नक्षत्रे शंकर नामधेयस्य आरुद्रा नक्षत्रे सुजन नामधेयस्य शुभगोत्रोद्भवस्य नक्षत्रे शरद जोशी नामधेयस्य नक्षत्रे आशा नाम्या शुभनक्षत्रे अपर्णा नाम्या शुभनक्षत्रे आश्लेषा नामधेयस्य भारद्वाज गोत्रोद्भवस्य रोहिणी नक्षत्रे कावेरी नाम्या शाय नामधेयस्य पूर्वा नामधेयस्य शुभगोत्रोद्भवस्य शुभनक्षत्रे
भवानी नाम्या भारद्वाज गोत्रोद्भूत राषड़ा नक्षत्रे वासुदेव नामधेयस्य पुरुष नक्षत्रे श्रीप्रिया नाम्या मूला नक्षत्रे श्रेयस नामधेयस्य पुराभद्र नक्षत्रे संहिता नाम्या केचन गोत्रोद्भूतस्य शुभ नक्षत्रे आशुरा नाम्या शव नक्षत्रे रोहित नामधेयस्य ज्येष्ठा नक्षत्रे आरती नामधेयस्य अमृतशुक्ल गोत्रोद्भूतस्य पूजा नक्षत्रे कल्याण नामधेयस्य ऋषिरा नक्षत्रे राधिका नाम्या उल्वाषा नक्षत्रे अन्या नामधेयस्य मौनभावर्गस्य गोत्रोद्भूतस्य अश्विनी नक्षत्रे दक्षिणामूर्ति नामधेयस्य अश्विनी नक्षत्रे पूर्णिमा नाम्या कृतिका नक्षत्रे विघ्नेश नामधेयस्य कृतिका नक्षत्रे श्रावण नामधेयस्य अच्युत कृषि गोत्रोद्भूतस्य पूर्वाभाद्रा नक्षत्रे रवि नामधेयस्य पूर्वाषाढ़ा नक्षत्रे अन्य रमा नामधेयस्य शुभ नक्षत्रे सुमन नामधेयस्य दीप्ति नाम्याः सकुटुम्बानां गोत्रोद्भूतस्य शुभ नक्षत्रे मनोज नामधेयस्य पाण्डिल गोत्रोद्भूतस्य शुभ नक्षत्रे बाबूशर्मा नामधेयस्य भारद्वाज गोत्रोद्भूतस्य अनुराधा नक्षत्रे चंद्रशेखर नामधेयस्य पूर्वाभाद्रा नक्षत्रे अनुषा नाम्या नक्षत्रे अश्वित कंदा नामधेयस्य भरणी नक्षत्रे श्रीनिवास राव नामधेयस्य शुभ नक्षत्रे वेंकटलक्ष्मी नाम्या काश्यप गोत्रोद्भूतस्य शुभ नक्षत्रे लवानंद नामधेयस्य शुभ नक्षत्रे शिखा नाम्या शुभ नक्षत्रे वैभव श्री नामधेयस्य कौंडेश गोत्रोद्भूतस्य शुभ नक्षत्रे श्री रामलिंगेश्वर प्रकाश फणिकुमार नामधेयस्य रेवती नक्षत्रे स्वर्णलता नाम्या पुनर्वसु नक्षत्रे अनंत सूर्या नामधेयस्य शुभगोत्रोद्भूतस्य तुला नक्षत्रे वेणुगोपाल नामधेयस्य अनुराधा नक्षत्रे नामधेयस्य उल्वाजला नक्षत्रे सान्वी नामधेयस्य पूर्वफल्गुणी नक्षत्रे विष्णु नामधेयस्य काश्यप गोत्रोद्भूतस्य शुभ नक्षत्रे विभव सिंह नामधेयस्य चतुर्थपाल गोत्रोद्भूतस्य अनुराधा नक्षत्रे प्रसाद नामधेयस्य उत्तरफल्गुणी नक्षत्रे प्रशांति नाम्या विशाखा नक्षत्रे तरुण रेड्डी नामधेयस्य शुभगोत्रोद्भूतस्य पूर्वफल्गुणी नक्षत्रे उदय शेट्टी नामधेयस्य रेवती नक्षत्रे उर्मिला नाम्या पूर्वफल्गुणी नक्षत्रे सादर नामधेयस्य चित्ता नक्षत्रे जाह्नवी नाम्याः आत्रे गोत्रोद्भूतस्य पूर्वाषाढ़ा नक्षत्रे शुभगोत्रोद्भूतस्य विश्वामित्र गोत्रोद्भूतस्य कृतिका नक्षत्रे रामकुमार नामधेयस्य कनिष्ठा नक्षत्रे माधवी रामकुमार नामधेयस्य पूर्व नक्षत्रे प्रणव नामधेयस्य शुभगोत्रोद्भूतस्य तुला नक्षत्रे कार्तिकेयी नाम्याः ज्येष्ठा नक्षत्रे वैलपल्ल नामधेयस्य कृतिका नक्षत्रे वैशालिनी नाम्या ता नक्षत्रे सर्वेश्वरन नामधेयस्य कैवल्य गोत्रोद्भूतस्य पूर्वाभाद्रा नक्षत्रे राजेश्वर नामधेयस्य श्रवण नक्षत्रे सुमन रेखा नामधेयस्य रोहिणी नक्षत्रे अंकिता नाम्या विशाखा नक्षत्रे अक्षिता नाम्या विशाखा नक्षत्रे अश्विता नाम्या नक्षत्रे हिरणगुरु नामधेयस्य शुभ नक्षत्रे भारती नाम्या शुभ नक्षत्रे अरुणा नाम्या सकुटुम्बानां सर्वेषां भक्तमहाजनानां मम कुटुम्बस्य क्षेम धैर्य वीर्य विजय आयुः आरोग्य ऐश्वर्य अभिवृद्धि सिद्ध्यर्थं धर्म अर्थ काम मोक्ष फल प्राप्ति सिद्ध्यर्थं विशेषेण समस्त सन्मंगल अवाप्यर्थं लक्ष्मी वेंकटेश्वर स्वामिनः सन्निधौ सत्यनारायण व्रत पूजांगं तदंगं
महागणपति पूजा कलश पूजा पंचलोक पालक पूजा आदित्यादि नवग्रह देवता पूजा अष्टदिक्पालक देवता पूजा महालक्ष्मी समेत सत्यनारायण व्रत पूजा आचार्य मुखेन कारयिष्ये। ओम ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवोपात्मने ओम गणानां त्वा गणपतिं हवामहे कविं कवीनाम् उपमश्रवश्रवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदालुच्छृण्वन् भूतभस्ते ददातनम् ओम भूः महागणपतिमावायामि ओम भुवा महागणपतिमावायामि ओम सुवा महागणपतिमावायामि मोद्भवत्सुवः महागणाधिपतये नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यपद्यं समर्पयामि मुखे आचमनं समर्पयामि तपयामि तानं समर्पयामि तानान्तराचमनं समर्पयामि उपवीतार्थे अक्षतान् समर्पयामि आभरणार्थे अक्षतान् समर्पयामि गन्धां धारयामि गन्धस्योपरि हरिद्राचूर्णं समर्पयामि कुङ्कुमासिन्दूराणि समर्पयामि पुष्पैः पूजयामि ओम सुमुखाय नमः ओम एकदन्ताय नमः ओम कपिलाय नमः ओम गजकर्णिकाय नमः ओम लंबोदराय नमः ओम विकटाय नमः ओम विघ्नराजाय नमः ओम धूमकेतवे नमः ओम गणाध्यक्षाय नमः ओम बालचन्द्राय नमः ओम ईशपुत्राय नमः ओम सर्वसिद्धिप्रदायकाय नमः ओम गं गणपतये नमः नानाविध परिमल पत्रपुष्पाणि समर्पयामि परिमल धूपमाग्रापयामि साक्षात् प्रत्यक्ष दीपं संदर्शयामि ओम देत्वत्सुजातवेदोपक्रन्दनसम्भवा जीवनम् अदिशो दिशाम् ओम भोर्भुवस्सुवः सत्यं सत्येन वर्धञ्चामि अमृतोपतृणोति स्वाहां प्राणाय स्वाहा अपानाय स्वाहा ज्ञानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा ब्रह्मणे स्वाहा ओम गं गणपतये नमः इदमिदमिदम् अमृतफलं नैवेदयामि ओम कदलीफलं नैवेदयामि पूगीफल ताम्बूलानि समर्पयामि समस्तराज उपचारान् समर्पयामि ओम नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते अत्तुलम्बोदराय एकदन्ताय विघ्नविनाशने शिवसुताय श्रीवरदमूर्तये नमो नमः वक्रतुंड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्व कार्येषु सर्वदा महागणाधिपतये नमः मनसा भीष्ट प्रार्थनापूर्वक नमस्कारान् समर्पयामि सर्वेषां भक्तानां महागणपति प्रसाद सिद्धिरस्तु तदङ्गं कलशपूजां करिष्ये ओम कलशस्य मुखे विष्णु कंठे रुद्रशमाश्रिताः मूले दत्ते दो ब्रह्मा मध्ये मातृगुणासुताः उषासुता करो सर्वे सप्तद्वीपे वसुन्धरा ऋग्वेदो दुर्वेदो सामवेदो अथर्वणा अंगे सर्वे कालश्रमाश्रिताः गंगे चैव नैचैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु आयातु देवा पूजार्थं दुर्दक्षेकारका कलशदेवताभ्यो नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि पादयोः पाद्यं पाद्यमस्तयोः अर्घ्यमध्यं मुखे आचमनं समर्पयामि तपयामि तानं समर्पयामि तानान्तराचमनं समर्पयामि परिमलधूपमाग्रापयामि साक्षात् प्रत्यक्षदीपं सन्दर्शयामि ओम भोर्भुवस्सुवः यथा भागतः कदलीफलं नैवेदयामि पूगीफल ताम्बूलान् समर्पयामि समस्तराज उपचारान् समर्पयामि तदङ्गं पंचलोकपालकपूजां करिष्ये ओम एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् साङ्गं सायुधं समानं सशक्ति सपत्नी सपुत्र पत्नी पुत्र परिवार समेतं गणपतिं लोकपालकं आवाहयामि स्थापयामि पूजयामि
ओम प्रणो देवी सरस्वती वाजरेवती धीराविद्रवतो ब्रह्मदिज्ञानं प्रथमं बृहत्सा सुजीवतश्रुतो वेनावादमज्ञापमात्साविष्टातसयोनि मदतत्सैवासाङ्गं सायुधं तवानं सशक्तितपत्नीतपौत्र पत्नीपुत्रपरिवारसमेतं ब्रह्माणं लोकपालकं मवायामि स्थापयामि पूजयामि इदं विष्णुर्विचक्रमे त्रेदानतदे पदं समूढमस्य भागं सुरे त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाप्यः ततो धर्माणि धारयन् विष्णोर्कर्माणि पच्यते यतो व्रतानि पच्यते ओम साङ्गं सायुधं समानं विदक्तीतपत्नीतपौत्र पत्नीपुत्रपरिवारसमेतं ओम भूः विष्णुं लोकपालकं आवाहयामि स्थापयामि पूजयामि ओम इंद्रं त्र्यंबकं यजामहे सुगन्धिं पुष्टिवर्धनं पूर्वार्घवन्दनात् पुष्टोरुष्टिरिमावृतात् ओम गौरी विमायतलिलानि तक्षत्येकपतीति पति चातुष्पति अष्टापति नवपति बुभुवसि सहस्राक्षरा परमे व्योमन् साङ्गां सायुधां सवानां सशक्ति सपत्नी तपौत्र पत्नी पुत्र परिवारसमेतम् ओम भूः गौरी समेत रुद्रं लोकपालकम् आवाहयामि स्थापयामि पूजयामि अवायित पंचलोकपालक देवताभ्यो नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि आतनं समर्पयामि पादयोः वाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे आचमनं समर्पयामि परिमलधूपमाग्रापयामि साक्षात् प्रत्यक्षदीपं सन्दर्शयामि ओम भूर्भुवस्सुवः सत्यं दत्तेन प्रसिञ्चामि अमृतोपस्रणमते स्वाहा अवायित पंचलोकपालकदेवताभ्यो नमः इदमिदमिदमिदं कदलीफलं काश्मीरफलं निवेदयामि पूगीफल ताम्बूलान् समर्पयामि समस्तराज उपचारान् समर्पयामि गण्यपात्रं पूर्णं ददाति मधुव्यो आदेति एकदा ब्रह्मण उपरति एकदैव यजमानायुस्तेजो ददाति सर्वेषां संकल्पितमहाजनाः पंचलोकपालकदेवता प्रसादफलसिद्धिरस्तु तदङ्गम् आदित्याय नमः पूजां करिष्ये ओम सूर्याय नमः ओम सत्येन रजता वर्तमानो निवेशेन समर्थिं च हिरण्येन सवितारतेन देवो याजमानानि वच्चन् अग्निं दूतं वृणीमहेवोतारं वेदम् अस्य यज्ञस्य सुकृतम् येषामीरे पशुपति पशूनां चतुष्पदां मृतद्विपदां विस्कृतोऽयं यज्ञं भावेतोरायत्पोषायजमानत्रदन्तो ओम सूर्यग्रहं रक्तवर्णं रक्तमाल्यां वरदनं रक्तक्षत्र ध्वजरथपदाकाशोभितं दिव्यं वेदं प्रदक्षिणीकुर्वाणं साङ्गं सायुधं सवानं सशक्तितपत्नीतपौत्र पत्नीपुत्रपरिवारसमेतम् ओम भूः सूर्यग्रहमावाहयामि स्थापयामि पूजयामि ओम चंद्राय नमः ओम चंद्रग्रहं श्वेतवर्णं श्वेतमाल्यां वरदनं श्वेतक्षत्रादं दिव्यं वेदं प्रदक्षिणीकुर्वाणं साङ्गं सायुधं सवानं सशक्तितपत्नीतपौत्र पत्नीपुत्रपरिवारमेतमस्मिन् मण्डले देवता प्रत्यदेवता दयिताय चन्द्रग्रहमावाहयामि स्थापयामि पूजयामि ओम अंगारग्रहाय नमः ओम अंगारग्रहं रक्तवर्णं रक्तमाल्यां वरदनं रक्तक्षत्र ध्वजरथपदाकाशोभितं दिव्यं वेदं प्रदक्षिणीकुर्वाणं साङ्गं सायुधं सवानं सशक्तितपत्नीतपौत्र पत्नीपुत्रपरिवारमेतमस्मिन् मण्डले अधिदेवता प्रत्यधिदेवता दयिताय अंगारग्रहमावाहयामि स्थापयामि पूजयामि ओम बुधग्रहाय नमः ओम बुधग्रहं पीतवर्णं पीतमाल्यां वरदनं पीतक्षत्र ध्वजरथपदाकाशोभितं दिव्यं वेदं प्रदक्षिणीकुर्वाणं साङ्गं सायुधं सवानं सशक्तितपत्नीतपौत्र पत्नीपुत्रपरिवारसमेतं बुधग्रहमावाहयामि स्थापयामि पूजयामि ओम बृहस्पतिग्रहाय नमः ओम बृहस्पतिग्रहं कनकवर्णं कनकमाल्यां वरदनं कनकक्षत्र ध्वजरथपदाकाशोभितं दिव्यं वेदं प्रदक्षिणीकुर्वाणं साङ्गं सायुधं सवानं सशक्तितपत्नीतपौत्र पत्नीपुत्रपरिवारसमेतम् ओम भूः बृहस्पतिग्रहमावाहयामि स्थापयामि पूजयामि ओम शुक्रग्रहाय नमः ओम शुक्रग्रहं श्वेतवर्णं श्वेतमाल्यां वरदनं श्वेतक्षत्र ध्वजरथपदाकाशोभितं दिव्यं वेदं प्रदक्षिणीकुर्वाणं साङ्गं सायुधं सवानं सशक्तितपत्नीतपौत्र पत्नीपुत्रपरिवारसमेतं शुक्रग्रहमावाहयामि स्थापयामि पूजयामि ओम तन्नो देवीरभिष्टया आपो भवन्तु भीतये
श्रेयोलमिष्टबन्धुनः प्रजापतेरत्वतेतानन्यो विश्वादातानि परिता बुभुव यत्कामादनयुक्तापदयोरयीणाम् इमयमश्रीराङ्गिरविपितृविसंविधानः आत्मावन्ध्रादयनो राजा विजामादयत्वा शनेश्वरग्रहं नीलवर्णं नीलमाल्याम्बरधरं नीलक्षत्र ध्वजरथपताकाशोभितं दिव्यं मेरं प्रदक्षिणे कुर्वाणन्दाङ्गं दायिदं दवानन्दशक्तिदपत्नीदपौत्र पत्नीपुत्रपरिवारमेदम् अस्मिन् मण्डले अतिदेवता प्रत्यतिदेवता दयिताय शनेश्वरग्रहमावायामि स्थापयामि पूजयामि ॐ राहवे नमः कया नक्षत्राभवतोति सदा वृतस्तका कया च चिष्टया वृता राहुग्रहं धूम्रवर्णं धूम्रमाल्याम्बरधरं धूम्रक्षत्र ध्वजरथपताकाशोभितं दिव्यं मेरम् अप्रदक्षिणे कुर्वाणं दाङ्गं दायिदं दवानं दुरक्तीतपत्नीतपौत्र पत्नीपुत्रपरिवारमेदम् अस्मिन् मण्डले अतिदेवता प्रत्यतिदेवतादयिताय ॐ भूः राहुग्रहमावायामि स्थापयामि पूजयामि ॐ केतवे नमः केतं गृह्णन् केतवे पेशो पर्यापेशते स्वभुषद्विरायत ब्रह्मदेवानां पदवीकवीनां ऋषविप्लानां वैशो मृगाणां चैनो रुद्रानाग सुतदुर्बलानागत्सोदमत्ते दिने मन्ये सचित्रचित्रं चतयन्तमस्मै चित्रक्षत्रादितं योधा चन्द्रं वीरं पुरन्तं चन्द्रचन्द्राग्नते स्वा अस्मिन् मण्डले केतुग्रहं चित्रवर्णं चित्रमाल्याम्बरधरं चित्रक्षत्रध्वजरथपताकाशोभितं दिव्यं मेरं प्रदक्षिणे कुर्वाणं साङ्गं दायिदं दवानं दुरक्तीतपत्नीतपौत्र पत्नीपुत्रपरिवारमेदं केतुग्रहमावायामि स्थापयामि पूजयामि ॐ आदित्यादिनवकरदेवताभ्यो नमः ध्यायामि ध्यानं समर्पयामि अवाहयामि आसनं समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यमध्यं समर्पयामि मुखे आचमनं समर्पयामि तपयामि स्नानं समर्पयामि ॐ आपोजिष्ठामि ओपवत्तानभोज्य तदातनः महेरणाय सक्षते यो वर्तवत ऊर्ध्वतस्य बाधेतेनः उषतीर्वमातरः तस्मा अरङ्गमामवो यत्शक्तया यजन्मता आपोदनयताचिनः आदित्यादिनवग्रहदेवताभ्यो नमः परिमलधूपमाग्रापयामि साक्षात् प्रत्यक्षदीपं सन्दर्शयामि ॐ भूर्भुवस्सुवः आदित्यादिनवग्रहदेवताभ्यो नमः इदमिदमिदमिदं कदलीफलं निवेदयामि प्राणाय स्वा पानाय स्वा दानाय स्वा दानाय स्वा समानाय स्वा ब्रह्मणे स्वाहा कदलीफलं निवेदयामि पूगीफलताम्बूलानि समर्पयामि ॐ नमः सूर्याय चन्द्राय मङ्गलाय बुधाय च गुरुशुक्रो शनिभ्यश्च राहवे केतवे नमो नमः ॐ सङ्कल्पितमादनाः आदित्यादिनवग्रहप्रदातसिद्धिरस्तु यो दोष समदनि तद्दोषपीडा परिहारोऽस्तु आदित्यादिनवग्रहप्रदातसिद्धिरस्तु ॐ इन्द्रं वो विश्वदत्पर्यवामे जनेभ्यात्माकमस्तु केवलः ॐ इन्द्राय नमः ॐ अग्निं दूतं वृणीमहे गोचारं विश्ववेदसं हस्तयज्ञस्य सुकृतम् इन्द्रं दिक्पालकं आवाहयामि यमं दिक्पालकं आवाहयामि निरुतिं दिक्पालकं आवाहयामि वरुणं दिक्पालकं आवाहयामि वायुं दिक्पालकं आवाहयामि कुबेरं दिक्पालकं आवाहयामि ईशानं दिक्पालकं आवाहयामि अवायित हस्तदिक्पालकदेवताभ्यो नमः ध्यानमावाहनादमस्तोपचारान् समर्पयामि अस्य श्री सत्यनारायण स्वामी प्राणप्रतिष्ठापने विनियोगः ओम आमङ्गुष्टिकानाभ्य नमः क्लीं तद्जनेभ्य नमः क्लों मध्यमाभ्य नमः आमनामिकाभ्य नमः क्लीं करुष्टिकाभ्य नमः क्लों करुष्टाभ्य नमः मृदयाय नमः श्रीं हृदय स्वादिषाय षटे कवचाय नेत्रत्रयाय षटे अस्त्राय फटे बोधभवसदिग्बन्धः ॐ शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिविद्यान गम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं नीलवर्णं
पीतवस्त्रं ध्यायेत् श्रीवत्स भूषितं गोविन्दं गोकुलानन्दं ब्रह्माद्यै रविपूजितम् आवायिते गुणातीतं नारायणं सत्यनारायणं प्रभुं नीलवर्णं पीतवस्त्रं ध्यायेत् श्रीवत्सभूषितं गोविन्दं गोकुलानन्दं ब्रह्माद्यै रविपूजितम् आवायिते गुणातीतं सत्यनारायणं प्रभुं लोकनाथं त्रिलोकेशं कौस्तुभां वरणं हरिं सत्यनारायण स्वामिने नमः। आवाहितो भव स्थापितो भव सन्निहितो भव अवकुण्डितो भव सुप्रसिद्धो भव सुप्रसन्नो भव वरदो भव प्रसीद प्रसीद स्वामिन् सर्व जगन्नाथ यावत् पूजा अवसारणं तावत् तत् प्रीतिभावेन बिम्बेऽस्मिन् कलशेऽस्मिन् सन्निधिं कुरु सत्यनारायण स्वामिने नमः। आवाहयामि स्थापयामि पूजयामि आवाहनन्तरं मधुपर्कं निवेदयामि वो मधुवातालुदायते मधुक्षरं सिन्धवः माद्वीन्न सन्तोषति मधुरक्षमदोषति मधुमत्पार्थिवगं रजः मधुक्षोणस्सुनपितान् मधुमान्नो वनस्पतिर्मधुमागम् अस्तु सूर्यः माद्वीर्गावो भवन्तु नः। ॐ आपोजिष्ठामि यो भुवस्तानभोज्य ददातु नः हेरणाय चक्षुरुदत्तस्य पादयते अनः उशतीर्व मातरः तस्मारङ्गमामव यश्चक्षयाय जन्मता आपोदनयतादिना ॐ आप्याय सुतमे सुते स्नेहं पादसुसङ्गते क्षीरेणात्मभयामि आप्याय सुतमे सुते विश्वतक्षोभविष्णुयं ममावादत्तसङ्गते क्षीरेणात्मभयामि ॐ दधिक्राविन्नो कारुणं ओरस्य भाजिनः सुरभिनो मुखाकलते प्रणायोगं चिकारणते तत्नात्मभयामि ॐ शुक्रमसि ज्योतिरसितेजोऽसि देवो वत्सवितोत्पुनः तच्चित्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः आज्येनात्मभयामि ॐ मधुवातानुदायते मधुक्षरन्ति सन्तवः माद्वीन्न सन्तोषधीः मधुलक्कमदोषधि मधुमत्पार्थिवकं रजः मधुक्षोणस्सुनपितान् मधुमान्नो वनस्पतिर्मधुमागम् अस्तु सूर्यः माद्वीर्गावो भवन्तु नः मधुमधुमधुनात्मभयामि ॐ स्वातपवतु दिव्याय जन्मने साधु नाम्ने चक्रयात्मभयामि ॐ चक्रतारान्तरं कुलोदकेनात्मभयामि ॐ सहस्रशीरुषा पुरुषः सहस्राक्षसहस्रपाद तपोमिन् विश्वतो ऋत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष एवेदकं सर्वं यद्भूतं यत्यभव्यम् उतामृतत्वस्यैषानः यतन्नेनातिरोहति एतावानस्य महिमां ततोऽध्यायागुष्यपूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्वोदयेत्पुरुषः पादोऽस्येहाभवात् पुनः अतो विश्वं व्यक्रामत् शासनानशने अभि तस्मात् विराट जायत विराजो अधिपुरुषः सजातोऽत्यरिक्षत पश्चाद्वो विमतो पुरः यत्पुरुषेण अभिजाः देवा यज्ञमतन्वता वसन्तोऽस्यासीदार्यं ग्रीष्मयुग्मशरद्भिः सप्तास्यासुन्दरितयः त्रिसप्तसमितकृताः देवायद्यज्ञं तन्वानाः अपद्मन् पुरुषं वशं तं यज्ञं वरजसे प्रोक्तन्
पुरुषं जातमद्भुतः तेन देवाय दन्तः सात्यार्वयक्षये तस्मात् यज्ञात् तन्मौतः रुचस्तामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्मात् यजुस्तस्मादजायत तस्मादस्वाजायन्त एके चोभयाततः तावोगजज्ञिरे तस्मात् जावयः यत्पुरुषं व्यददुः तदिता व्यकल्पयन् मुखङ्क्यमस्य कौ बाहो चाभुरूपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः पूरो तदस्य यद्वैश्यः पद्यागं श्रोत्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो जायत मुखादिन्द्रस्साग्निश्च प्राणाद्वायुरजायत नाभ्यासीदन्तरिक्षं श्रीकृष्णोद्यौ समवर्तत पद्याम्बो विद्युति षष्ठोत्रात् तथा लोकागम् अकल्पयन् वेदाहमेतं पुरुषं भान्तम् आदित्यवर्णं तपदस्तु पादे सर्वाणि रूपाणि विचित्यधीरः नामानि कृत्वा विनुदास्ते தாத்தா அப்படியே போயிட்டு எல்லாருக்கும் போட்டு ரெண்டு போடுறது अभ्यर्धाता पुरस्तात्युजायहार चक्रप्रविद्वान् प्रतिचत्रतत्रः तमेवं विद्वान् अमृतैक भवति नान्यप्तन्तायनाय विद्यते नक्षत्रे साई कृष्ण कृतिका नक्षत्रे शिवराम सत्यनारायण ओम अवायित रमादयित सत्यनारायण स्वामिने नमः पंचामृतस्तारं समर्पयामि ओम वेदसूक्ततमायुक्ते यज्ञकारसमन्विते स्वरवर्णप्रदे देवा वासुदे प्रतिगिख्यता सत्यनारायण स्वामिने नमः वस्त्रयुग्मं समर्पयामि ओम ब्रह्म विष्णुमेश्वर्यत् यन्निर्मितं ब्रह्मसूत्रकं तेन यज्ञोपवीतेन प्रियतां कमलापतिः सत्यनारायण स्वामिने नमः यज्ञोपवीतां समर्पयामि श्रीकण्ठं चन्दनं दिव्यं कण्ठाख्यं सुमनोहरं विलेपनं सुरश्रेष्ठा चन्दनं प्रतिगिख्यतां दिव्यपरिमळ चन्दनं समर्पयामि मल्लिकादि सुगन्धीनि माल्यादीनि वै प्रभो मया कृतानि पूजार्थं पुष्पाणि प्रतिगिख्यतां सत्यनारायण स्वामिने नमः पुष्पमालिकां समर्पयामि ओम सत्यनारायण स्वामिने नमः पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यपद्यं समर्पयामि मुखे आचमनीं समर्पयामि ओम हवायुत नमासयुत सत्यनारायण स्वामिने नमः ओम मल्लिका सुगंधीनि माल्यादीनि वै प्रभो मया हृदानि पूजार्थं पुष्पाणि प्रतिगिख्यतां सत्यनारायण स्वामिने नमः पुष्पमालिकां समर्पयामि ओम सत्यनारायण स्वामिने नमः पादयोः पाद्यं हस्तयोः अर्घ्यपद्यं मुखे आचमनीं समर्पयामि परिमलधूपमाग्रापयामि वनस्पतेरसद्भूतोऽण्डाख्यो कुक्कुलुरः क्रेयत्सर्वदेवानां धूपोऽयं प्रदीक्षतां साध्यं तिवर्तनं एकं वह्निना योजितं मया दीपं गृहाणदेवे च त्रैलोक्यं द्विरापः सत्यनारायणस्वामिने नमः धूपदीपान् समर्पयामि ओम ह्रीः ओम अग्निमेदे पुरोहितं यज्ञस्य देवमृत्युं होतारकं रत्नदातवं हरि ओम ह्रीः ओम जेत्वा वायवत्व देवोऽवत्सविता प्रार्पय दोक्षेष्टतमाय कर्मणे ह्रीः ओम अग्नाय भीतये नृणानो व्यतातये निहोता तत्सु परेष ह्रीः ओम शन्नो देवीरभिष्टाय आप भवन्तु भीतये श्रेयोरभिष्टबन्धुनः ओमित्यग्रे व्याहरेत् नमयति भक्त्यात् नारायणायत्युपरिष्टात् ओमित्येकाक्षरं नमयति द्वे अक्षरे नारायण एति पञ्चाक्षराणि ये तद्वै नारायण
साष्टाक्षरं पदं यो ह वै नारायण साष्टाक्षरं पदमध्येति अनुबृहत्सर्वमायुरेति इन्दते प्राजापत्यं राजपुरुषं तथोऽमृततो प्रवक्षतेति य एवं वेद यत्योपनिषत् हवायितरमातैतनारायणस्वामिने नमः वेदोक्तमन्तोष्पाञ्जलिं समर्पयामि अथ सत्यनारायणस्वामिने नमः अङ्गपूजां करिष्ये ॐ नारायणाय नमः पादौ पूजयामि ॐ तेजसायिने नमः गुल्पौ पूजयामि कालस्वरूपिणे नमः जङ्गे पूजयामि विश्वरूपाय नमः दारुणिं पूजयामि जगन्नाथाय नमः मुखे पूजयामि सत्यवाचे नमः वक्त्रं पूजयामि शीशाय नमः नासिकां पूजयामि रवीन्द्रलोचनाय नमः नेत्रे पूजयामि दिक्स्तोत्रे नमः स्तोत्रे पूजयामि सर्वव्यापिने नमः शिरा पूजयामि सत्यनारायण स्वामिने नमः सर्वाणि अङ्गानि पूजयामि ॐ अथ नामपूजां करिष्ये केशवाय नमः नारायणाय नमः माधवाय नमः गोविन्दाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः शीतलाय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः सत्यनारायण स्वामिने नमः नामपूजां समर्पयामि अथ आवरणपूजां करिष्ये ॐ नारायणाय नमः नराय नमः अच्युताय नमः आदिबद्धशून्याय नमः विष्णवे नमः हरये नमः श्रुतिसंहारकारुण्ये नमः दामोदराय नमः सत्यनारायण स्वामिने नमः प्रथमावरणपूजां समर्पयामि ऋग्वेदाय नमः दुर्वेदाय नमः सामवेदाय नमः अथर्वणवेदाय नमः भक्तिमण्डलाय नमः सोममण्डलाय नमः सूर्यमण्डलाय नमः सत्यनारायण स्वामिने नमः द्वितीयावरणपूजां समर्पयामि वासुदेवाय नमः सङ्कर्षणाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः दोक्षयाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः सत्यनारायण स्वामिने नमः तृतीयावरणपूजां समर्पयामि ॐ सूर्याय नमः चन्द्राय नमः अङ्गारकाय नमः बुधाय नमः बृहस्पतये नमः शुक्राय नमः शनेश्वराय नमः रावे नमः केतवे नमः सत्यनारायण स्वामिने नमः चतुर्थावरणपूजां समर्पयामि इन्द्राय नमः अग्रये नमः यमाय नमः निरुणते नमः वरुणाय नमः वायवे नमः कुबेराय नमः ईशानाय नमः सत्यनारायण स्वामिने नमः पंचवावरणपूजां समर्पयामि मेषाय नमः ऋषभाय नमः मिथुनाय नमः कटकाय नमः सिंहाय नमः कन्याय नमः वृश्चिकाय नमः धनुषे नमः मकराय नमः कुम्भाय नमः मीनाय नमः सत्यनारायण स्वामिने नमः षष्ठवावरणपूजां समर्पयामि ओम महेश्वरी नमः कौमार्ये नमः वैष्णव्ये नमः वरारोहाय नमः चामुण्डाय नमः इन्द्राण्ये नमः लोकमात्रे नमः दैत्यदर्पधारिण्ये नमः दुरादुर पूजिताय नमः महालक्ष्म्यै नमः सत्यनारायण स्वामिने नमः सप्तवाहनपूजां समर्पयामि मत्स्याय नमः कूर्माय नमः वरागाय नमः नारसिंहाय नमः वामनाय नमः भार्गवरामाय नमः बलरामाय नमः दशरथरामाय नमः कृष्णाय नमः कल्कुरे नमः सत्यनारायण स्वामिने नमः अष्टवाहनपूजां समर्पयामि तथा सत्यनारायण स्वामी सर्वेषां सङ्कल्पितमाचनात् क्षेमस्थैर्यवीर्यविजय आयुरारोग्यैश्वर्यसिद्ध्यर्थं सत्यनारायण स्वामिनुग्रहेण इष्टकाम्यार्थफलसिद्ध्यर्थं मनःसङ्कल्पितकार्यानुकूल्यता सिद्ध्यर्थं सत्यनारायण स्वामिनुग्रहेण अष्टोत्तरदिव्यनामावृजाञ्च करिष्ये ओम सत्यदेवाय नमः ओम सत्यात्मने नमः ओम सत्यभूताय नमः ओम सत्यपुरुषाय नमः ओम सत्यनाथाय नमः ओम सत्यसाक्षिणे नमः ओम सत्ययोगाय नमः ओम सत्यज्ञानाय नमः ओम सत्यज्ञानप्रियाय नमः ओम सत्यहृदये नमः ओम सत्यसङ्कल्पाय नमः ओम सत्यप्रभवे नमः ओम सत्येश्वराय नमः ओम सत्यकर्मणे नमः ओम सत्यपवित्राय नमः ओम सत्यमङ्गलाय नमः ओम सत्यकल्पाय नमः ओम सत्यप्रजापतये नमः ओम सत्यविक्रमाय नमः ओम सत्यजिह्वाय नमः ओम सत्याच्युताय नमः ओम सत्यवीराय नमः ओम सत्यमोहाय नमः ओम सत्यधर्माय नमः ओम सत्यकृताय नमः ओम सत्यसन्तुष्टाय नमः ओम सत्यवराहाय नमः ओम सत्यपरायणाय नमः ओम सत्यपूर्णाय नमः ओम सत्यौषधाय नमः ओम सत्यशाश्वताय नमः ओम सत्यप्रवर्तनाय नमः ओम सत्यविवे नमः ओम सत्यज्येष्ठाय नमः ओम सत्यज्येष्ठाय नमः ओम सत्यविक्रमणे नमः
ओम सत्यधृणे नमः ओम सत्यमोदाय जलधृणे नमः ओम सत्यमोदाय नमः ओम सत्यकृताय नमः ओम सत्यकृतवे नमः ओम सत्यकालाय नमः ओम सत्यनारायण नमः ओम सत्यवसवे नमः ओम सत्यवत्सलाय नमः सत्यवसवे नमः ओम सत्यमोहाय नमः ओम सत्यरुद्राय नमः ओम सत्यब्रह्मणे नमः ओम सत्यामृताय नमः ओम सत्यवेदांगाय नमः ओम सत्यसदक्रमणे नमः ओम सत्यभोक्त्रे नमः ओम सत्यसुदये नमः ओम सत्याचिदाय नमः ओम सत्येश्वराय नमः ओम सत्यसंगाय नमः ओम सत्यवर्गाय नमः ओम सत्यनियमाय नमः ओम सत्यवेदाय नमः ओम सत्यवेद्याय नमः ओम सत्यपीयूषाय नमः ओम सत्यभयाय नमः ओम सत्यधर्माय नमः ओम सत्यसुरानंदाय नमः ओम सत्यसागराय नमः ओम सत्यपदे नमः ओम सत्यसिंहाय नमः ओम सत्यमृगाय नमः ओम सत्यलोकपालकाय नमः ओम सत्याचिदाय नमः ओम सत्येश्वराय नमः ओम सत्यदिक्पालकाय नमः ओम सत्यधनुर्धराय नमः ओम सत्यभुजाय नमः ओम सत्यवाक्याय नमः ओम सत्यगुरवे नमः ओम सत्यन्यायाय नमः ओम सत्यसाक्षिणे नमः ओम सत्यामृताय नमः ओम सत्यवायुवे नमः ओम सत्यधनुराचकराय नमः ओम सत्यनाथाय नमः ओम सत्यनीरजाय नमः ओम सत्यश्रीपदाय नमः ओम सत्यकुक्याय नमः ओम सत्योदराय नमः ओम सत्यहृदयाय नमः ओम सत्यकालाय नमः ओम सत्यनाराय नमः ओम सत्यहस्ताय नमः ओम सत्यभावे नमः ओम सत्यसिंहाय नमः ओम सत्यमुखाय नमः ओम सत्यधनुषाय नमः ओम सत्यनादिकाय नमः ओम सत्यशोष्टे नमः ओम सत्यधरदे नमः ओम सत्यमुकुटाय नमः ओम सत्याम्बराय नमः ओम सत्याभरणाय नमः ओम सत्यायुधाय नमः ओम सत्यश्रीवल्लभाय नमः ओम सत्यकुक्याय नमः ओम सत्यदृढाय नमः ओम सत्यग्रहरूपिणे नमः ओम श्री सत्यनारायण स्वामी परब्रह्मणे नमः अष्टोत्तरदिव्यनामा पूजा समर्पयामि। समर्पयामि वनस्पतेन तद्भूतोऽण्डाख्यकुरुरा अग्रे यत्सर्वदेवानां धूपोऽयं प्रदीप्यतां ताज्यं दिवर्तं विक्तं वह्निना योजितं मया दीपं घ्राणदेवेश त्रैलोक्यं दिविरापः सत्यनारायणस्वामिने नमः धूपदीपानि समर्पयामि। ओम इदं फलं मया देवा परिपूर्णं तदस्तु अमोघं पुंडरीकाक्षं सत्यनारायण स्वामिने नमः नानाविध पंचफलानि समर्पयामि। यन्मया भक्तियुक्तेन पत्रं पुष्पं फलं जलं निवेदनं च नैवेद्यं तद्गृहाण अनुकंपया मंत्रहीनं क्रियाहीनं भक्तिहीनं जनार्दन यत्पूजितं मया देवा परिपूर्णं तदस्तु ते प्रायश्चित्तानि अशेषानि अमोघं पुंडरीकाक्षं नरसिंहं दैत्यसूदनं ऋषिकेशं जगन्नाथं वागीशं वरदायकं गुणत्रयं गुणातीतं गोविन्दं गरुडध्वजं जनार्दनं जानकीतं जानकी वल्लभं हरिं प्रणमामि सदा भक्त्या नारायण मतः परं दुर्गमे विषमे घोरे शत्रुभिः परिपीडिते निस्तारयस्व सर्वेषु तथा नित्या नयेषु च नामानि एतानि संकीर्त्य ईप्सितं फलमाप्नुयात् सत्यनारायणं वन्देऽहं कामदं प्रभुं लीलया विततं येन तस्मै नमो नमः। आवाहित रमासहित सत्यनारायण स्वामिने नमः। मनसा अभीष्ट प्रार्थन पूर्वक प्रदक्षिण नमस्कारान् समर्पयामि। यानि कानि च पापानि
जन्मान्तरतानि वै तानि तानि विरच्यन्ति प्रदक्षिणं पदे पदे पापोऽहं पापात्मा पापकर्म पापसम्भवः पाहि मां कृपया देवादृणागतवत्तरान्यथा नास्ति दिवे दृढोयात् प्रतिभावेन रक्ष रक्षोदनार्दना ओम सब बोलो श्री सत्यनारायण स्वामी भगवान की ओम ज्ञानानंदमयं देवं निर्मलस्फटिकाकृतिम् आधारमन्तविद्यानामयकृपात्मे सत्यनारायण स्वामी कथां श्रावयामि सत्यनारायण स्टोरी You all can follow, he's going to read. Sri Satyanarayana Story, Sri Venkateswara Temple, Pittsburgh, PA. Chapter 1. Shaunaka and 88,000 other rishis assembled at the forest of Naimisaranya and asked Maharishi Sutta, narrator of the Purana, O Maharishi, please tell us how mankind can attain salvation. Maharishi Sutta answered, even Narada Muni had asked Lord Vishnu, the consort of Lakshmi, the same question. Let me repeat what Lord Vishnu told Narada. Please listen carefully. Narada, during one of his regular journeys to the various worlds, came to the earth. There he saw people suffering as a result of their past deeds. To remove their suffering and offer salvation, Narada traveled to Vishnu Loka and found Lord Vishnu adorned with Khan Chakra, Gada and lotus in his four hands, and a garland around his neck. Narada spoke humbly, O Supreme Lord, the Savior of the destitute and the troubled, I surrender at thy feet. Lord Vishnu greeted Narada and asked, tell me what you want and I will fulfill your wishes. Narada replied, O Bhagavan, people on earth are suffering in many ways as a result of their past sinful deeds. Please bestow thy grace and reveal to me as to how they can be helped. Lord Vishnu replied, mankind can rid itself of all its sorrows by performing a puja called Satyanarayana Puja. This puja, when performed according to religious rites, will bring happiness, peace of mind, and wealth in this life and salvation beyond. On hearing this, Narada was filled with joy and addressed Lord Vishnu. O Lord, in your infinite grace, please tell me the details of the puja that you have just mentioned, how and when to perform it, and who has performed it before. Lord Vishnu answered, this puja can be performed on a full moon day. One must invite his friends and relatives and perform the puja with devotion, offering fruits, ghee, milk, curd, butter, wheat flour, sugar, and honey to God. After the puja is completed, he must read the story of Lord Satyanarayana and then distribute prasadam to everyone. The puja thus performed will bring fulfillment of one's wishes. Particularly in Kali Yuga, this puja can bring contentment. Chapter 2. Maharishi Sutta continued addressing the assembled rishis. O rishis, I will now tell you who have all observed the Satyanarayana Vrata in the past. Once there lived a very poor Brahmin in the beautiful city of Kasi. Plagued by acute hunger, he used to wander about in search of food. Lord Vishnu took the form of an old man, appeared before the poor Brahmin and asked, friend, why are you wandering aimlessly? The Brahmin replied, sir, I am a very poor man. Unable to bear the pangs of hunger, I beg for alms. Sir, if you know a way out of this misery, please tell me. Lord Vishnu, who was in the guise of an old man, replied, O Brahmin, Lord Satyanarayana grants the wishes of all his devotees and removes their sorrows. So you should perform his puja and reap its benefits. Lord Vishnu then explained the details of the Satyanarayana Vrata to the Brahmin and disappeared. The poor Brahmin resolved to perform the puja. After a sleepless night, he got up early in the morning and went to beg for alms. His mind fixed on only one thing, namely the puja. That day he got a lot of money with which he brought fruits, milk, curd, and honey and performed the puja with his friends and relatives. With Lord Satyanarayana's grace, he shed his poverty and lived a contented life. Every month on the full moon day, he performed the puja and finally attained moksha, salvation. Maharishi Sutta continued. One day when this Brahmin from Kasi was observing Satyanarayana Vrata, a woodcutter entered his house and asked for water. Seeing the Brahmin perform the puja, the woodcutter inquired about the puja. The Brahmin who had been bestowed with Lord Vishnu's grace spoke. This is called Satyanarayana Vrata. One who observes the Vrata will be blessed by the Lord. I myself have been bestowed with wealth.
The woodcutter was delighted to hear this. He learned the proper way to perform the puja, ate the prasad that was offered, and went his way. With Lord Satyanarayana in his mind, the woodcutter resolved that he would observe the Vrata with whatever he was going to earn by selling firewood that day. He went to that part of the city where rich people lived, sold the firewood, and made twice the normal profit. Pleased with this luck, the woodcutter bought banana, sugar, ghee, milk, curd, honey, and wheat flour, and performed the Satyanarayana puja with his friends and relatives. By Lord Satyanarayana's grace, he too acquired enough wealth, lived comfortably, and finally attained moksha. Chapter 3. Maharishi Sutta continued, O best of ascetics, I will now tell you the story further. In the olden days, there lived a wise king by the name Ulkamukha. He had mastered all his senses and always spoke the truth. He used to go to the temple every day and offer gifts to the Brahmins. His lotus faced wife was a pure and pious woman. One day, the royal couple were performing Satyanarayana Puja at the banks of the river Bhadrashila. At that time, a merchant called Sadhu sailed by. Seeing the king perform some puja, Sadhu stopped his boat, got off, and addressed the king humbly. O king, could you kindly tell me what you are doing with such devotion and concentration? The king replied, O Sadhu, I have no children. In order that I may be blessed with children, I am worshipping the Lord Almighty Satyanarayana. On hearing this, Sadhu spoke humbly, O king, please tell me how to perform the puja. I would like to observe the vrata, as I too have no children. The king told him all the details. Sadhu returned home and with great joy told his wife that they should perform Satyanarayana puja, which will fulfill their desire to have children. He then resolved to perform the puja after the child was born. By the divine grace, Sadhu's wife Leelavati soon conceived and in due course gave birth to a beautiful girl who was named Kalavati. One day, Leelavati reminded her husband of his promise to perform Satyanarayana puja. Sadhu told his wife that he would do at the time of his daughter's wedding and got busy with his work. In the meanwhile, Kalavati grew up and blossomed into a lovely girl. Sadhu sent out messengers to find a suitable bridegroom for his daughter. One of his messengers found a good-natured and handsome boy in a Vaishya family from Kanchannagar. Sadhu found the boy to be a suitable match for his daughter and celebrated her marriage with great pomp and show. But Sadhu completely forgot about the Satyanarayana Puja and the Lord placed a curse. Sadhu went on a business trip with his son-in-law. He started to trade in Ratnapur, which was ruled by King Chandraketu. During the time he was in Ratnapur, some thieves robbed the king's treasury and were running away. The king's soldiers followed them in hot pursuit. The frightened thieves threw all the things they had robbed near Sadhu and his son-in-law and escaped. Finding the things of king's treasures near Sadhu and his son-in-law, the king's soldiers thought that they were the thieves, arrested them and brought them before the king. The king ordered them to be chained and thrown into prison. Because of Lord's Maya, nobody even listened to what Sadhu had to say in his defense. King Chandraketu also confiscated all their merchandise. Lord Satyanarayana's curse did not spare even Sadhu's wife. Some robbers broke into her house and Leelavati lost everything. One day Kalavati was very hungry and went out of the house. She wandered here and there, stopped at the house where Satyanarayana Puja was being performed. She stayed at that place until the puja was finished and ate the prasad that was offered. When she reached home, it was very late in the night. Leelavati asked her where she had been. Kalavati told her mother that she was listening to Satyanarayana Katha in somebody's house. Leelavati at once remembered her husband's promise to perform the puja and resolved to observe the Satyanarayana Vrata herself. She collected all her relatives and friends and prayed to Lord Satyanarayana to forgive their sins. Lord Satyanarayana was pleased with Leelavati's prayers. He appeared before King Chandraketu in his dreams and told him to release the two merchants from prison as they were not the real thieves. If the king failed to do so, Lord Satyanarayana warned that his kingdom, wealth, and children would all disappear. Next morning, the king told his counselors about his dream and ordered Sadhu and his son-in-law to be released and brought before him. The latter were frightened and stood before the king with bowed heads. The king talked to them gently and said, You too have suffered greatly because of your faith, but now there is nothing to fear. The king returned their merchandise, gave them new clothes and gifts, and bade them goodbye. Chapter 4. Sadhu and his son-in-law loaded their boat with the riches given to them by the king and sailed homewards. Lord Satyanarayana wanted to test Sadhu further. He took the form of an ascetic with a trident,
appeared before Sadhu and asked him what he was carrying in his boat. Without realizing that the ascetic was indeed Lord Satyanarayana in disguise, Sadhu laughed mockingly and said, "You Brahmin, were you thinking of stealing my things? We do not have any valuables in the boat except leaves and creeper plants." Whereupon Lord Satyanarayana replied, "O Sadhu, so be it." The god then departed in great haste and stood by the seashore. When Sadhu went into his boat, he discovered to his horror that the boat was filled with leaves and creeper plants, just as he had falsely told the ascetic. Sadhu swooned at the sight, but was revived by his son-in-law, who spoke, "This must be the curse of the ascetic. He must be a mystic. Let's go to him and ask for his forgiveness." The two merchants went to the seashore where the ascetic was meditating. They fell at his feet and repeatedly begged for his forgiveness. Pleased by Sadhu's devotion, the Lord said, "Sadhu, do not weep. You suffer because you have broken your promise time and time again." On hearing this, Sadhu prayed to God, "O Lord, even Brahma and other devas, drowned in your Maya, cannot comprehend your various forms completely. How can I, with my limited ability, comprehend your various forms? I pray according to my limited knowledge. Please show me your true form and bless me." Upon hearing this, God was pleased and granted his wishes by restoring his merchandise in the boat and disappeared. The two merchants then joyfully sailed homewards. On reaching their hometown, they sent a messenger to their wives to inform them of their safe arrival. At that time, Leelavati and Kalavati were performing Satyanarayana Puja. Leelavati quickly finished the puja and asked her daughter to do so. She then hurried to the seashore to meet her husband. Kalavati, in her eagerness to meet her husband, forgot to eat the prasad and rushed to the seashore. This action of hers angered Lord Satyanarayana. He caused the boat and her husband to drown in the sea. Not finding her husband, Kalavati started weeping. All were wonderstruck and frightened. Sadhu was at a loss to know what to do. Thinking it was Lord Satyanarayana's Maya, he announced to everybody that he would perform Satyanarayana Puja and prayed to Lord Satyanarayana again and again. At this, Lord Satyanarayana, the savior of the sinners, was very pleased and said, "O Sadhu, your daughter did not eat the prasad in her haste to see her husband, and so I made him and the boat disappear. Let her go home and take the prasad and return." On hearing this, Kalavati rushed home and ate the prasad. When she returned to the seashore, she found to her joy her husband and the boat. Then Sadhu returned home happily with his relatives, performed Satyanarayana Puja on every full moon day. With God's grace, he enjoyed all the comforts in this world and finally attained salvation. Chapter 5. Maharishi Sutta continued. Once there was a king called Tunga Dwaja who underwent a lot of misery because he refused the Satyanarayana Prasad. One day after hunting, he was resting under a tree. Cowherds were happily performing Satyanarayana Puja nearby. The king in vanity refused the prasad they offered. When he reached his palace, he found that his kingdom, all his sons, his wealth, and everything had disappeared. Then it occurred to him that Lord Satyanarayana was probably angry with him. He went back to the cowherds, prostrated himself before Lord Satyanarayana, and performed the puja with great devotion. The Lord showered the blessings, and the king regained everything he had lost earlier. He lived happily and reached Vaikuntha after his death. Maharishi Sutta said, "O holy man, I have narrated to you the Satyanarayana Katha, which was originally told by Lord Vishnu to Narada Muni. By observing this vrata, mankind can attain salvation. In this Kali Yuga, observance of this vrata can lead to gratification of one's wishes." Thus ended the narration of Maharishi Sutta, after which Shaunaka and other rishis returned to their respective places. Govinda. बोलो सत्यनारायण भगवान की। ओम सत्यनारायण स्वामी पूजानंतरम पुनर्पूजां च करिष्ये। पुनर्पूजार्थमिदमातरं समर्पयामि। अर्घ्यं समर्पयामि, पाद्यं समर्पयामि, आचमनं समर्पयामि, समर्पयामि, दानं समर्पयामि, दानान्तरं समर्पयामि, छत्रं समर्पयामि, चामरं विशयामि, गीतं श्रावयामि, आन्दोलिकं समर्पयामि। सत्यनारायण स्वामिने नमः। एते गन्धपुष्पधूपाक्षतनैवेदनदर्भोपचारान् समर्पयामि। ओम देवतत्पादपदप्रथमे भाभ्यां भूत्नोत्ताभ्यां ओम प्रणाय स्वाहा, अपानाय स्वाहा, दानाय स्वाहा, उदानाय स्वाहा, समानाय स्वाहा, ब्रह्मणे स्वाहा। इदमिदमिदमिदं नानाविधपदविशेषानि निवेदयामि। उगीफलताम्बूलानि समर्पयामि, समस्तराजोपचारान् समर्पयामि। योपां पुष्पं वेद पुष्पवान् प्रजावान् पुष्पवान् भवति। चन्द्रमा वापां पुष्पं
पुष्पवान् प्रजावान् वृषभान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति सत्यनारायणत्वावनेव वेदोक्तमन्त्रोष्पाञ्जलिं समर्पयामि ॐ सहस्रजीरुषं देवं विश्वाक्षं विश्वसम्भवं विश्वन्नारायणं देहमक्षरं परमं प्रभं विश्वतः परमान् नित्यं विश्वन्नारायणगं हरिं विश्वमेवेदं पुरुषत्वविश्वोपजीवति पतिं विश्वस्यात्मेश्वदकं चात्वदकं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणपरः नारायणपरं ब्रह्म तत्त्वन्नारायणपरः यज्ञकिञ्चिज्जः सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिस्तदत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविगं समुद्रेऽन्तं विश्वसम्भवं पद्मकोशप्रतीकाशकं हृदयं चाप्यतोमुखम् अतो दृष्ट्यापितस्यां तेनाभ्यामुपरितिष्ठति हृदयं तद्विजानीयात् विश्वत्तायतनं महत् सन्ततकं शिराभिस्थूलं भक्त्या कोशसन्निभम् तस्यान्ते सुरगं सोक्तं तत्त्वं सर्वं प्रतिष्ठितं तस्य मध्ये अन्यशिखान्योर्ध्वावस्थितः नीरतो यतमध्यस्था विद्युल्लेखे भवास्वरा नीवारशोकवत्तन्वी पीतावात्यात्तनुपमा तस्याशिखाया मध्ये परमात्मा भवस्थितः स ब्रह्मा सेन्द्रत्वोक्षर परमस्वराट् हृदगं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् अग्निन्नपातु कृत्तिका नक्षत्रं देवमिन्द्रियम् इदमासां निसक्तरम् अविराधं जुहोतना यस्य भान्तिरत्मयो यत्र केतवः यस्येमावनानसकृत्तिकालपि संवदान अग्निन्नो देवस्सु विते तदातु ॐ तद्विष्णो परमं पदकं सदा पत्रन्निरोरयः दिवि भजक्षुरादधं पञ्चमोजाग्रवाकं तस्य विञ्जते विष्णोर्य परमं पदं पर्याप्या अनन्तरायाय सर्वस्वमोदिराष्ट्र उत्तर महद्भवति सर्वस्याप्ते सर्वस्य सर्वमे पदेनाप्नोति सर्वं जयति श्रियकान्ताय कल्याण हृदयेर्दयेत्तिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् लक्ष्मीतविभ्रमालोकशुभ्र विभ्रमचक्षुषे चक्षुषे सर्वलोकानां वेङ्कटेशाय मङ्गलम् श्रीवेङ्कटाद्रिलिङ्गाग्रमङ्गला मरणाङ्ग्रहे मङ्गलानां निवासाय श्रीनिवासाय मङ्गलम् सर्वावयवसौन्दर्यसम्पदा सर्वते तदां सदा सम्मोहनायात्तु वेङ्कटेशाय मङ्गलम् नित्याय निरवध्याय सत्यानन्दजितात्मने सर्वान्तरात्मने श्रीमत् वेङ्कटेशाय मङ्गलम् श्रीमत्सुन्दरजामाद्रिमुनिमानसवातिने सर्वलोकनिवासाय श्रीनिवासाय मङ्गलम् मङ्गलाशासनपरैर्मदाचार्यपुरोगमैः सर्वैश्चपूर्वैराचार्यै विकृतायात्तु मङ्गलम् ॐ नमो नमो भवदिजाय भारान्नाङ्गेतृदामेत्यग्रे भागं देवेभ्यो विदधात् प्रायुन्द्रचन्द्रमाद्रदीर्घमायुः वक्त्राब्दे भाग्यलक्ष्मीः करतलकमले सर्वदा दानलक्ष्मीः गोर्दण्डे वीरलक्ष्मीः हृदयदरसुजे भूतकारुण्यलक्ष्मीः खड्गाग्रे शौर्यलक्ष्मीः निखिलगुणगणाडम्बरे सर्वाङ्गे सौम्यलक्ष्मीः
మయత విజయతాం సర్వసామ్రాజ్యలక్ష్మీ ఆరోగ్యం ఆవిదాం శోభామానం మహీయతే ధాన్యం ధనం వశుబుద్ధలాభం శత సంవత్సరం దీర్ఘమాయు